पाद नमस्कार पोन्गुरुवायरपन पादनमस्कारं जगदम्बिकेय त्रिपुरसुन्दरिक पादनमस्कारः शिवपञ्चाक्षरस्तोत्रं नागेन्द्रहाराय त्रिलोचनाय भस्मांगराकाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमदनादमहेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशनाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिखाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौधमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जडाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय